सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। शासनस्य मुख्यं लक्ष्यम्। पूर्वं कश्चन राजकुमारः आसीत्। तस्य यौवराज्याभिषेकः निश्चितः। कदाचित् सः स्वस्य विद्यागुरुं प्रणम्य अपृच्छत्, आचार्यवर्य, उत्तमं शासनं यदि अपेक्षितं स्यात् तर्हि किं करणीयम् इति। यस्य देशस्य राजा शक्तिसम्पन्नः भवेत् तत्रैव उत्तमं शासनं भवितुमर्हति इति अवदत् आचार्यः। राजा शक्तिसम्पन्नः कथं भवेत्? युवराजः पुनः अपृच्छत्। तदर्थं त्रयः अंशाः मुख्याः भवन्ति। प्रजाः आहाराभावं न अनुभवेयुः इति तु प्रथमः अंशः। शस्त्रास्त्राणाम् अभावः देशे न उत्पद्येत इति तु द्वितीयः अंशः। राज्ञी शासने च प्रजानां विश्वासः विनष्टः न भवेत् इति तु तृतीयः अंशः। एते त्रयः अंशाः यत्र भवेयुः तत्र शासनं सुस्थिरं तिष्ठेत् इति अवदत् आचार्यः। एतेषु त्रिषु यदि कोऽपि अंशः परित्यक्तव्यः भवेत् तर्हि कः अंशः आदौ त्याज्यः इति अपृच्छत् युवराजः। शस्त्रास्त्राणां संग्रहः परित्यक्तुं शक्यः इति अवदत् आचार्यः। युवराजः पुनः अपृच्छत्, शिष्टयोः अपि अन्यतरः यदि परित्याज्यः स्यात् तर्हि किं परित्यक्तव्यम् इति। तदा आहारसंग्रहः परित्यक्तुं शक्यः आचार्यः अवदत्। आहाराभावे समुत्पन्ने प्रजाः कथं वा जीवेयुः इति कुतूहलेन अपृच्छत् युवराजः। आहाराभावकारणतः प्रजानां कष्टं भवेत् इति तु सत्यम्। केचन मरणं प्राप्नुयुः अपि। तस्य निवारणाय कोऽपि मार्गः कथञ्चित् अन्वेष्टुं शक्यः। किन्तु राज्ञः विषये प्रजानां विश्वासः यदि अपगच्छेत् तर्हि सर्वनाशः एव भवेत्। अतः प्रजानां विश्वासः कथमपि रक्षणीयः। युवराजः अवदत्, एवं तर्हि शासनस्य मुख्यं लक्ष्यं तु प्रजाहितमेव शासनस्य मुख्यं लक्ष्यम्। शासनं सर्वदा अपि जनहितसाधकमेव स्यात्। राजत्वम् अधिकारसूचकं पदं न, अपि तु प्रजासेवकत्वसूचकं स्थानम् इति बोधितवान् आचार्यः। उत्तमस्य बोधनस्य प्राप्त्या सन्तुष्टः युवराजः आचार्यं भक्त्या प्रणम्य ततः निर्गतवान् स्वकार्याय।